सर्वेभ्यो नमः। एकैश्वर्ये स्थितोऽपि प्रणत बहुफले यस्वयं कृत्तिवासा कान्ता सम्मिश्रदीपोऽपि अविषयमनसां यः पुरस्ताद्यतीनाम् अष्टाभिर्यस्य कृत्स्नं जगदपि तनुभिर्बिभ्रतो नाभिमानः सन्मार्गालोकनाय व्यपनयतु समस्तामसीं वृत्तिमीशः। पूर्वं भासस्य नाटकानि वयम् अद्राक्ष्म। इदानीं कालिदासस्य नाटकानि अवलोकयितुम् इच्छामि। तत्र आदौ कालिदासस्य विषये कानिचन वचनानि विवक्ष्यामि। यस्याश्चोरश्चिकुरनिकरो कर्णपूरो मयूरः भासो हासः कविकुलगुरुः कालिदासो विलासः हर्षो हर्षो हृदय वसतिः पंचबाणस्तु बाणः केशां नैषा कथय कविता कामिनी कौतुकाय इति प्राचीनानां पद्ये कालिदासः सरस्वत्याः विलासः इति वर्ण्यते। संस्कृतभाषायाः कविषु अत्यन्तप्रसिद्धः कालिदासः एव। वाल्मीकेः व्यासाच्च अनन्तरं संस्कृतभाषायाः अतीव श्रेष्ठः कविः भारत संस्कृतेः श्रेष्ठः प्रतिनिधिः इति कालिदासः परिगण्यते। अयं कालिदासः कस्मिन् प्रदेशे उद्बभूव, कुत्र स्वकाव्यानि रचयामास, कस्य राज्ञः आश्रये जीवितं यापयामास, तस्य माता पितरौ कौ, तस्य गुरुः कः इति विषये वयं किमपि न जानीमः अद्यावधि। कालिदासस्य काव्येषु अन्ते महाकवेः कालिदासस्य कृतिषु अभिज्ञानशाकुन्तलं समाप्तम् इत्याद्येव वयं पश्यामः। काव्ये क्वापि स्वसम्बन्धिनं कमपि विषयं सः न ब्रवीति। अतः केवलं उदन्ताः वर्तन्ते, किंवदन्त्यः वर्तन्ते, कवीनां कल्पनाः वर्तन्ते, किन्तु वास्तवं किमिति वयं न जानीमः। लोके प्रसिद्धिरस्ति कालिदासः भोजराजस्य आस्थाने विललास इति, किन्तु तादृशं कथनं संपूर्णतः अवैज्ञानिकम्, अनैतिहासिकम्। भोजः 11 शतमाने मालवदेशे शास्ति स्म इति स्पष्टं शिलाशासनैः ज्ञायते। तेन भोजेन बहवः ग्रन्थाः रचिताः। शृङ्गारप्रकाशः, सरस्वती कण्ठाभरणं, समराङ्गणसूत्रधारः इत्यादयः बहवः ग्रन्थाः रचिताः। तत्र क्वापि सः कालिदासः मम आस्थाने बभूव इति न वदति। अतः केवलं जनकल्पनायां तथा वर्तते,
वस्तुतः कालिदासस्य भोजस्य च कालसम्बन्धः नास्ति। भोजः कालिदासम् अतीव गौरवेण पश्यति स्म इति अन्यदेतत्। एवं काचन प्रसिद्धिरस्ति, कालिदासः विक्रमादित्यस्य आस्थाने नवमणिषु एकः इति। किन्तु विक्रमादित्यः इति बिरुदम् अनेकेषां राज्ञां वर्तते। अतः कस्य विक्रमादित्यस्य आस्थाने अयं बभूव इति वक्तुं न शक्यते। ज्योतिर्विदाभरणनाम्नि ग्रन्थे धन्वन्तरि क्षपण कामर सिंह शंकु वेतालभट्ट घटकर्पर कालिदासः ख्यातो वराहमिहिरो नृपतेः सभायां रत्नानि वै वररुचिर्नव विक्रमस्य इति नवानां विदुषां नामानि तत्र कथ्यन्ते विक्रमस्य आस्थाने इति। तत्र एकः विक्रमादित्यः क्रिस्तशक आरम्भात् पूर्वं 750 वर्षे 57 BC इति कथ्यते। तस्मिन् काले शकम् आरम्भयामास, विक्रमशक इति तस्य नाम वर्तते। तस्य विक्रमस्य आस्थाने कालिदासः बभूव इति बहवः विश्वसन्ति। अत एव तेन विक्रमोर्वशीयम् इति नाटके तादृश विक्रमशब्दः प्रयुक्तः। वस्तुतः तस्मिन् नाटके नायिका उर्वशी, नायकः पुरूरवः। पुरूरवसं सा परिणयति। एवञ्च तत्र विक्रमोर्वशीयम् इति विक्रमस्य नाम तत्र कथं प्रविष्टम् चेत् स्व आश्रय धातुः विक्रमादित्यस्य नाम उज्ज्वलीकर्तुं कालिदासः एवं चकार इति काचन ऊहा। तत्र अन्यत् प्रमाणं नास्ति। अन्ये तु वदन्ति तस्मादपि प्राक्, क्रिस्तोः प्राक् द्वितीयशतमाने अग्निमित्रः नाम राजा भुवं शशास। ते तु ऐतिहासिकाः राजानः। मौर्याणां साम्राज्यस्य पतनादनन्तरं शृङ्गवंशस्य राजानः पृथिवीं शासति स्म। तत्र पुष्यमित्रस्य तस्य सुतः अग्निमित्रः, अग्निमित्रस्य सुतः वसुमित्रः इति एते क्रमशः भुवं पालयामासुः इति कथ्यते। तस्य अग्निमित्रस्य राजधानी विदिशा। विदिशायाः विचारः अतीव सन्तोषेण कालिदासेन मेघदूतेऽपि कथ्यते। तेषां दिक्षु प्रथित यशां विदिशाभिधानां राजधानी इति कथ्यते। इदानीमपि वर्तते सा नगरी विदिशा इति। अतः अग्निमित्रस्य आस्थाने कालिदासः बभूव। अन्यथा अग्निमित्रस्य कथां स्वीकृत्य मालविकाग्निमित्रम् इति नाटकं किमर्थं रचयति? अतः कालिदासः क्रिस्तोः पूर्वं द्वितीये शतमाने बभूव इति केषाञ्चन विदुषाम् अभिप्रायः अस्ति। किन्तु बहवः मन्यन्ते गुप्तवंशे चन्द्रगुप्तः इति एकः चक्रवर्ती आसीत्। सः चन्द्रगुप्तः अपि विक्रमादित्य पदवीं दधार, प्रशस्तिं दधार। अतः तस्य काले कालिदासः बभूव।
इति केषाञ्चन अभिप्रायः वर्तते। उज्जयिन्यां सः वसति स्म, अत एव मेघदूते मेघस्य मार्गं निर्दिशन् कालिदासः वदति, वक्रः पन्था यदपि भवतः प्रस्थितस्योत्तराशां सौधोत्संग प्रणय विमुखो मास्मभूः उज्जयिन्याः। यद्यपि रामगिरितः अलकां प्रति मार्गः कथ्यते, किन्तु वदति तव पन्थाः वक्रः भवतु, तत्र उज्जयिनीं दृष्ट्वा गच्छ इति। तथा कालिदासः यदा वदति, अतः उज्जयिन्यां तस्य पक्षपातः अधिकः। किं कारणमिति चेत् कालिदासः तत्र जीवति स्म इत्येव केषाञ्चन कथा वर्तते। तत् स्यात्, किन्तु निश्चिततया किमपि वक्तुं न सुलभं, कष्टमेव तत्। सः क्रिस्तशक 7म शतकात् पूर्वं बभूव इत्यत्र प्रमाणं वर्तते। कर्णाटकदेशे एव ऐहोळे नाम्नि प्रदेशे शिलाशासनं वर्तते, रविकीर्तेः शिलाशासनं। तस्य कालः तत्र निर्दिष्टः। अतः 34,600 वर्षे 634 AD इति आङ्ग्लभाषायां कथयन्ति, तस्मिन् वर्षे रचितं तत् शासनं। तस्मिन् शासने रविकीर्तिः कालिदासस्य नाम वदति। येनायोजिनवेश्म स्थिरमर्थविधौ विवेकिना जिनवेश्म सविजयतां रविकीर्तिः कविताश्रित कालिदास भारविकीर्तिः इति तत्र पद्यं वर्तते। तस्मात् कालिदासस्य भारवेश्च नाम रविकीर्तिः वदति। अतः तस्मात् कालात् पूर्वं कालिदासः बभूव इत्यत्र संशयो नास्ति। तदनन्तरञ्च तस्मिन्नेव काले 7म शतकस्य पूर्वार्धे हर्षवर्धनः उत्तरभारतं शास्ति स्म। उत्तरापथेश्वरः, तस्य आस्थाने कविरासीत् बाणः। एतत् स्पष्टं हर्षचरितात् ज्ञायते। तस्मिन् हर्षचरिते आदौ बाणः स्वयं कालिदासस्य नाम उल्लिखति। निर्गतासु नवाकस्य कालिदासस्य सूक्तिषु प्रीतिर्मधुरतार्द्रासु मञ्जरीष्विव जायते इति बाणः वदति। मधुरसार्द्रासु कालिदासस्य सूक्तिषु कस्य प्रीतिः न जायते इति वदति। अतः कालिदासः तस्मिन् काले प्रसिद्धः इति निश्चितं ज्ञायते। ततः परन्तु क्वापि शासने तस्य नाम नास्ति। ततः पूर्वं शासनेषु तस्य नाम नास्ति। अतः तस्मिन् काले बभूव इति दृढं वक्तुं वयं न शक्नुमः। ततः प्राक् आसीत् इति ज्ञायते। अपि च अयं कालिदासः नाटककारात् भासात् उत्तरकाले बभूव। तत् कथं ज्ञायते इति चेत् मालविकाग्निमित्रे कालिदासः भासस्य नाम उल्लिखति। भाससौमिल्ल कविपुत्रादीनां प्रबन्धान् अतिक्रम्य वर्तमानकवेः कालिदासस्य क्रियायां कथं बहुमानः इति वाक्यं तत्र वर्तते प्रस्तावनायाम्। अतः कालिदासस्य काले एव भासः, सौमिल्लः अथवा सौमिल्लकः, एवं कविपुत्रः
इति नाटककाराः प्रसिद्धाः आसन्। अतः भासात् ऊर्ध्वकाले अर्वाचीनकाले कालिदासः बभूव इत्यत्र संशयः नास्ति। एवं भरतस्य नाट्यशास्त्रस्य रचनायाः अनन्तरं कालिदासः बभूव। तत् कथं ज्ञायते इति चेत् विक्रमोर्वशीये नाम नाटके कालिदासः भरतस्य नाम वदति। मुनिना भरतेन यः प्रयोगः भवति श्वष्टरसाश्रयो निविष्टः तमद्य भर्ता मरुतां द्रष्टुमनाः सलोकपालः इति वदति। अतः अष्टरसाश्रयस्य भरतनाट्यशास्त्रस्य ज्ञानं कालिदासे आसीत्। कालिदासः जानाति। तस्मात् भरतनाट्यशास्त्रात् अर्वाचीनकाले अयं स्वकाव्यानि रचयामास इति स्पष्टं ज्ञायते। एतादृशः कालिदासः कति काव्यानि रचयामास इति विवेचनायां क्रियमाणायां कथ्यते 3 नाटकानि अयं जग्रन्थः। तत्र संशयः नास्ति। सर्वेषु नाटकेषु कालिदासस्य नाम वर्तते। अतः मालविकाग्निमित्रं, विक्रमोर्वशीयम्, अभिज्ञानशाकुन्तलम् इति नाटकत्रयम् अस्य कृतिषु गण्यते। एवं रघुवंशं नाम महाकाव्यं, कुमारसम्भवं नाम महाकाव्यं कालिदासस्य रचनासु वर्तेते इत्यत्रापि संशयः नास्ति। ततः लघुकाव्येषु अथवा खण्डकाव्येषु मेघदूतं कालिदासस्य रचना। मेघदूतमेव कालिदासस्य प्रसिद्धेः कारणमिति वदन्ति। एवं ऋतुसंहारम् इति एकं काव्यं वर्तते। सा कालिदासस्य रचना वा न वा इत्यत्र संशयः वर्तते। कथमिति चेत् कालिदासादूर्ध्वं बहवः अलङ्कारिकाः, बहवः सुभाषितसङ्ग्रहकाराश्च कालिदासस्य पद्यानि उदाजह्रुः स्वग्रन्थेषु। कस्मिन्नपि ग्रन्थे, तादृश अलङ्कारग्रन्थे वा सुभाषितसङ्ग्रहे वा ऋतुसंहारस्य एकमपि पद्यं न दृश्यते। अभिज्ञानशाकुन्तलस्य, मालविकाग्निमित्रस्य, विक्रमोर्वशीयस्य, एवं रघुवंशस्य, कुमारसम्भवस्य, मेघदूतस्य च प्रभूतानि उदाहरणानि अन्यत्र दृश्यन्ते। किन्तु ऋतुसंहारस्य एकमपि पद्यम् अन्यैः तादृशैः नोदाहृतम्। अतः ऋतुसंहारं वस्तुतः कालिदासस्य रचना वा न वा इत्यत्र विद्वांसः संशेरते। अयं कालिदासः भारतदेशस्य संस्कृतेः श्रेष्ठः प्रतिनिधिः इति अवादि स्म। तत्र तत् कथं ज्ञायते इति चेत् समग्रस्य भारतदेशस्य परिचयः तस्य आसीत्। मेघदूते रामगिरिः इति प्रदेशः सूच्यते। सः महाराष्ट्रे वर्तते। इदानीमपि रामटेक् इति तस्य नाम वर्तते। तत् स्थलं तत्रैव इदानीं कविकुलगुरु
कालिदास संस्कृत विश्वविद्यालयः स्थापितः। ततः आरभ्य हिमालय पर्वतेषु कैलासपर्वतं प्रति, तस्य समीपे अलका नगरं वर्तते कुबेरस्य, अलकां प्रति गन्तव्यं मेघेन इति कृत्वा कालिदासः मार्गं तावत् शृणु कथयतः इति मार्गं शृणु इति उक्त्वा सम्पूर्णं मार्गं निर्दिशति। तत्र ये पर्वताः मार्गे भवन्ति, याः नद्यः तत्र प्रवहन्ति, यानि नगराणि तत्र दृश्यन्ते, तेषां सर्वेषामपि वर्णनं करोति। एवं भारतदेशस्य परिचयः तस्य सम्यक् वर्तते। एवमेव रघुवंशे चतुर्थे सर्गे रघोः दिग्विजयं वर्णयति। रघु दिग्विजय वर्णनवेलायां प्रथमं सः पूर्वां दिशं प्रति जगाम, तत्रत्यान् नृपतीन् जयति स्म। ततश्च दक्षिणदेशम् आगतः। दक्षिणदेशे केरलानां विषयं कथयति, कर्णाटकदेशस्य विषयं कथयति, सह्याद्रेः नाम उल्लिखति। असह्य विक्रमः सख्यं दूरान्मुक्तमुदन्वता नितम्बमिव मेदिन्याः स्रस्तांशुकमलङ्घयत् इति सह्याद्रेः नाम कथयति। केरलानां विषये यदा कथयति तदा सैनिकाः नारिकेलासवं पपुः इति वदति। एकैकस्यापि देशस्य वर्णनं तथा करोति। एवम् उत्तरदेशं प्रति गच्छति, तत्र पारसिकाः इत्यादि। अतः समग्रस्य भारतदेशस्य परिचयः कालिदासस्य आसीत्। सर्वमपि जानाति। रघुवंशस्य षष्ठे सर्गे इन्दुमत्याः स्वयंवरे बहवः राजानः तत्र उपस्थिताः इति वर्णयति। अंगराजः, पाण्ड्यराजः दक्षिणदेशादागतः इन्दुमत्याः करं गृहीतुं स्वयंवरार्थं पाण्ड्योऽयमं सर्पित लम्बबाहुः इति पाण्ड्यस्य विषये कथयति के राजानः इति। अतः तत्रापि तस्य परिचयः अन्येषां राज्ञां विशेषाः के भवन्ति तस्य देशस्य इति। सुप्ताङ्गरागो नवचन्दनेन इति पाण्ड्यं वर्णयति। आभाति नीलातप रक्तसानुः सनिध्यरोद्गार इवाद्रिराजः इति। तत्र पाण्ड्यदेशे चन्दनवृक्षाः रोहन्ति, अतः चन्दनलेपनं कुर्वन्ति इति तत्र स्पष्टं ज्ञायते। एकैकस्यापि राज्ञः विशेषान् तथा वर्णयति। अतः तस्य भारतदेशसंस्कृतेः परिचयः श्रेष्ठः आसीत्। समस्तमपि भारतदेशं दृष्ट्वा तत्रत्यानां जनानां स्वभावं ज्ञात्वा सः काव्यानि रचयामास। अतः सः श्रेष्ठः प्रतिनिधिः समग्रस्य भारतदेशस्य इति ब्रूमः। अपि च तस्य को विशेषः इति चेत् सः यद्यपि शिवभक्तः, रघुवंशस्य रचनायामपि वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ इति पार्वती परमेश्वरयोः नाम गृह्णाति। एवं नाटकेषु त्रिष्वपि अष्टमूर्तिं शिवमेव वर्णयति। एकैश्वर्ये स्थितोऽपि
प्रणत बहुफले यः स्वयं कृत्तिवासः शिवस्य विशेषः प्रणताः ये भक्ताः सन्ति तेषां बहुफलस्य दाने एकैश्वर्ये स्थितः सर्वम् ऐश्वर्यं तस्य वर्तते सर्वमपि ददाति किन्तु स्वयं कृत्तिवासः गजकृत्तिं वस्त्रत्वेन धारयति एकैश्वर्ये स्थितोऽपि प्रणतबहुफले यस्वयं कृत्तिवासः कान्ता सम्मिश्र देहोऽपि अविषय मनसां यः परस्ताद् यतीनां यतयः सर्वमपि कान्ता संयोगं परित्यज्य विषय विमुखाः तपः कुर्वन्ति किन्तु तेषां सर्वेषामपि कः पूज्यः कः तेभ्यः उपरि वर्तते इति चेत् कान्ता सम्मिश्र देहः पार्वती तस्य वामभागे वर्तते कान्ता सम्मिश्र देहोऽपि अविषय मनसां यः परस्ताद् यतीनाम् अपि च अष्टाभिर्यस्य कृष्णं जगदपि तनुभिः बिभ्रतो नाभिमानः अष्टाभिः तनुभिः अष्टदेहाः तस्य पृथ्वी आकाशः इत्यादि एवं समस्तमपि जगत् बिभ्रतः अभिमानस्तु नास्ति इति शिवस्य अष्टमूर्तेः वर्णनं तत्र दृश्यते एवं विक्रमो ऋषियेऽपि वेदान्तेषु यमाहुरेकपुरुषं व्याप्य स्थितं रोदसी यस्मिन् ईश्वर इत्यनन्य विषयश्शब्दो यथार्थाक्षरः इति शिवमेव वर्णयति एवमेव अभिज्ञानशाकुन्तलेऽपि तत्र अष्टानामपि नामानि तत्र दृश्यन्ते या सृष्टिः स्रष्टुराद्या वहति विधिभूतं या हविः या च होत्री ये द्वे कालं विधत्तः श्रुतिविषयगुणा या स्थिता व्याप्य विश्वं या नाहुः सर्वबीजप्रकृतिरिति एवं अष्टमूर्तेः शिवस्य वर्णनः तत्रापि दृश्यते अतः सः शिवभक्तः शैवः इत्यत्र संशयः नास्ति किन्तु तस्य लोकदृष्टिः कीदृशी इति चेत् यदा विष्णुः वर्णनीयः तदा तमेव स्तौति यदा ब्रह्मा वर्णनीयः कुमारसम्भवे सर्वे देवाः इन्द्रादयः तं प्रत्येव ब्रह्माणं प्रत्येव गच्छन्ति तदा ब्रह्माणमेव तथा स्तौति जगदादिरणादिस्त्वम् इति तमेव वर्णयति अतः मूर्तित्रयेपि समानदृष्टिः तस्य एकः उत्कृष्टः अपरः निकृष्टः इति भावना नास्ति एकैव मूर्तिर्विविधे त्रिधा सा सामान्यमेषां प्रथमावरत्वम् इति कुमारसम्भवे वदति तत्र शिवपार्वत्यो पार्वती शिवयोः विवाहः यदा सम्पादनीयः तदा तत्र साक्षात् विष्णुः आगच्छति विवाहं द्रष्टुं ब्रह्मा पुरोहितरूपेण तत्र उपविशति अतः येषां त्रयाणामपि प्रथमत्वम् अवरत्वम् इति सामान्यम् एकस्मिन् समये विष्णुरेव परमः अन्यस्मिन् समये शिव एव परमः वस्तुतः एतेषु परस्परभेदः नास्ति इति दृष्टिः कालिदासस्य दृश्यते अतः भारतदेशस्य संस्कृतौ परमात्मानं प्रति या दृष्टिः वर्तते एकं सद्विप्रा बहुधा वदन्ति एकमेव सत् विप्राः बहुधा बहुभिः नामभिः कथयन्ति
अग्निम सुपर्णम आहुः नाना नामभिः कथयन्ति किन्तु सत्यम एकमेव इति भारतीय संस्कृतेः दृष्टिः कालिदासे प्रत्यक्षं प्रतिबिम्बिता वर्तते। अतः समग्रस्य भारतस्य संस्कृतेः श्रेष्ठः प्रतिनिधिः इति ब्रूमः। जीवने चत्वारः पुरुषार्थाः सन्ति। धर्मः, अर्थः, कामः, मोक्षः इति। सर्वेषु तस्य आसक्तिः आसीत्। कालिदासः केवलं विषयी न बभूव, विषयान् परित्यज इति न, सर्वस्यापि निष्कृष्टः कालः वर्तते, निर्दिष्टः कालः वर्तते। अत एव रघुवंशे यदा तेषां राज्ञां विशेषान् वर्णयति तदा तथैव कथयति। ये तावत् राजानः बाल्ये विद्याम् अभ्यस्यन्ति स्म, यौवने विषयैषिणां वार्धके मुनिवृत्तीनां योगेन अन्ते तं त्यजाम् इति चत्वारः अपि आश्रमाः तत्र निर्दिश्यन्ते। अतः तस्य योगविषयेपि आसक्तिः आसीत्, विद्यायामपि आसक्तिः आसीत्, गार्हस्थ्येपि आसक्तिः आसीत्। यौवने विषयेषुणां सः राज्ञां विषयं कथयन् दिलीपस्य विषये ब्रवीति, अप्यर्थकामो तस्यास्तां धर्म एव मनीषिणः। अर्थः कामः इति यद्वर्तते, स्थित्यै दण्डयतो दण्ड्यान् परिणेतुः प्रसूतये अप्यर्थकामो तस्यास्तां धर्म एव मनीषिणः। देशस्य स्थितिः, प्रजानां स्थितिः समीचीना भवति इति दृष्ट्या दण्ड्यान् दण्डयति। एवमेव परिणयं करोति। तस्य पत्नी वर्तते, सुधा नाम पत्नी तत्र वर्तते। प्रायः अन्याः अपि पत्न्यः तस्य स्युः। सुदक्षिणा पट्टमहिषी। तत्र पुत्रार्थं सः प्रयतते, वसिष्ठं प्रति गच्छति आश्रमम्। अतः परिणेतुः प्रसूतये इति वदति। उद्देशः प्रसूतिः स्यात्, पुत्रोत्पत्तिः स्यात् इत्येव। अतः तस्य अर्थकामौ अपि धर्म एव। प्रजानां विनयाधानात् रक्षणात् भरणादपि सपिता पितरस्तासां केवलं जन्महेतवः। सर्वासामपि प्रजानां विनयाधानं सः करोति स्म, राजा करोति स्म। विनयाधानं नाम विद्याभ्यासः स एव कारयति स्म। रक्षणात् शत्रुभ्यः रक्षणं राजा ददाति स्म। तेषां भरणं पोषणं तदपि राजा करोति स्म। एवं स्थिते तेषां शिशूनां पितरः इति ये गण्यन्ते ते किमर्थम् इति चेत्
केवलं जन्म हेतवः अन्यः सर्वः भारः राज्ञा उच्यते स्म। एतादृशी दृष्टिः तस्य। राजा कथं भवेत् इति सः सम्यक् जानाति स्म। सर्वासु प्रजासु राज्ञः समाना दृष्टिः। सर्वाः प्रजाः एकैकोऽपि जनः चिन्तयति स्म अहमेव मतो महीपतेः इति भावना जनानाम् आसीत्। अहं राज्ञः मयि विशेषवात्सल्यं वर्तते, विशेषप्रेम वर्तते, तथा सर्वेपि तथा भावयन्ति। सर्वासु प्रजासु एतादृशी दृष्टिः आसीत्। एवं राज्ञां स्थितिः, एवं जनानां स्थितिः, तत् सर्वमपि सः दृष्टवान्। मनुष्येषु यः प्रेम वर्तते, दम्पत्योः कीदृशः प्रेम, कीदृशी प्रीतिः वर्तते इति वयं मेघदूते पश्यामः। यक्षस्य यक्ष्यां कीदृशः प्रेम। एतस्मान् मां कुशलिनम् अभिज्ञानदानात् विदित्वा मा कौलीनात् चकितनयने मयि अविश्वासिनी भूः। स्नेहान् आहुः किमपि विरहे ध्वंसिनः ते त्वभोगात् इष्टे वस्तुनि उपचितरसः प्रेम राशी भवन्ति इति वदति। जनानाम् अभिप्रायः वर्तते, यदा दम्पती सह वसतः तदानीं प्रेम वर्तते, यदा तौ वियुक्तो भवतः तदा प्रेम हीयते इति। तथा न इति वदति। स्नेहान् आहुः किमपि विरहे ध्वंसिनः, विरहकाले ध्वस्ताः भवन्ति प्रेमाणः इति वदन्ति, न तथा। इष्टे वस्तुनि उपचितरसाः प्रेम राशी भवन्ति इति। विरहकालेपि तादृशः प्रेम वर्धते एव तादृश दृष्टिः जीवने कालिदासस्य। किन्तु केवलं विषयमग्नः इति न, तस्य सदा दैवभक्तिः, मुमुक्षा, मोक्षेच्छा तस्य आसीत्। अत एव अभिज्ञानशाकुन्तले भरतवाक्ये किं वदति? प्रवर्ततां प्रकृतिहिताय पार्थिवः सरस्वती श्रुतिमहती महीयतां ममापि च क्षपयतु नीललोहितः पुनर्भवं परिगतशक्तिरत्नभूः। लौकिकं प्रयोजनं किं साधनीयमिति चेत् प्रवर्ततां प्रकृतिहिताय पार्थिवः। यः पार्थिवः अस्ति, यः राजा अस्ति, यः देशस्य शास्ता अस्ति, तेन प्रकृतिहिते मनः ध्येयम्। द्वितीयं किम् आशास्ते? सरस्वती, वाक्, साहित्य रूपा वाक्, सरस्वती, श्रुति महती। श्रुतिः वेदः, वेदैः या महत्त्वं प्राप्नोति तादृशी सरस्वती महीयतां, पूज्यतां, लोके पूज्यत्वं प्राप्नोति। ममापि च नीललोहितः शिवः पुनर्भवं क्षपयतु, ममापि च क्षपयतु नीललोहितः पुनर्भवं, पुनर्जन्म परिहरतु, मोक्षं ददातु इति समग्र दृष्टिः तस्य। जीवने विद्यापि सम्पादनीया,
किन्तु एतावता निस्सुखः न स्यात्। तत्र मानवजन्म सार्थकीकर्तुं सुखमपि प्राप्नुयात्, तथा मोक्षेपि दृष्टिं निदध्यात् इति तस्य दृष्टिः वर्तते। एतादृशस्य कालिदासस्य कृतिषु नाटकानि अतीव मुख्यानि। नाटकान्तं साहित्यम् इति ब्रूमः। साहित्यस्य अन्तिमा स्थितिः का इति चेत् नाटकरूपः। तत्र नाटकस्य उत्पत्तिः नाट्यशास्त्रे कथ्यते। सर्वे देवाः इन्द्रादयः सदा वेदान् शृण्वन्ति स्म। केवलं श्रवणसुखं कर्णसुखं तावदेव। अतः तेषां जामिता सञ्जाता। क्रीडनीयकमिच्छामो श्रव्यं दृश्यं च यद्भवेत्। दृश्यं श्रव्यं च यद्भवेत्। केवलं श्रव्यं भवति चेत् वयं न तृप्यामः, अपि तु यत् दृश्यं च भवति श्रव्यं च भवति, चाक्षुषं सुखमपि तत्र लभ्येत, तदिच्छामः इति देवाः प्रार्थयामासुः। तदा ब्रह्मा तेषाम् अनुग्रहाय नाट्यवेदं ससर्ज। तञ्च नाट्यवेदं देवेभ्यः बोधयित्वा देवाः नाट्यं कुर्युः, नाटकं प्रदर्शयेयुः इति इच्छति ब्रह्मा। किन्तु इन्द्रः वदति देवाः सर्वदा सुखलोलुपाः। ते नाटकं द्रष्टुं शक्नुवन्ति, न तु कर्तुं। तत्र शरीरश्रमस्य यः सोढा वर्तते, पाठ्यानां सर्वेषामपि कण्ठस्थीकर्तुं यस्य मनः सिद्धं भवति, तादृश एव नाट्यं बोधनीयः इति। अतः ब्रह्मा भरतम् आहूय तव पुत्रेषु इदं नाट्यशास्त्रं सङ्क्रामय इति वदति। भरतस्य 100 पुत्राः इति तत्र कथ्यते। पुत्रः इति शिष्याः इत्यभिप्रायः। जन्म द्विधा वंशो द्विधा विद्यया जन्मना च इति। जन्मना केषाञ्चन वंशः भवति, विद्यया अन्येषां जन्म भवति। विद्यया एव वंशः वर्धते। शङ्कराचार्याः, तेषां शिष्याः सुरेश्वराचार्याः, तेषां शिष्याः इति विद्यावंशः तत्र भवति। तत् करकमलसञ्जाता इति वयं ब्रूमः। तत् विद्या कृतं जन्म, विद्यावंशः तत्र भवति। अतः कालिदासः तादृशान् राज्ञः वर्णयित्वा श्रीमद् रामायणमपि रघुवंशे कतिभिश्चित् सर्गैः प्रदर्शयामास। एतादृशी शक्तिः अन्यस्य कस्य कवेः वर्तते इति कृत्वा कविकुलगुरुः कालिदासो विलासः इति कविकुलगुरुरिति तं प्रशंसन्ति। दासतां कालिदासस्य कवयः के न बिभ्रति। सः कालिदासः, सर्वे कवयः कालिदासस्य दासाः।
तदुक्तान् अर्थान् उपजीवन्ति सर्वेपि। अतः सर्वेपि कालिदासस्य दासतां बिभ्रति इति गंगादेवी वदति। एतादृशः कालिदासः स्वग्रन्थेषु विशेषतः नाटकेषु अतीव मुख्यान् विषयान् बोधयति। तत्र मालविकाग्निमित्रं नाम नाटकम्। अस्मिन् नाटके नायकः अग्निमित्रः। अग्निमित्रः इति यथा पूर्वम् अहम् अवादिशं तथा ऐतिहासिकः एकः मनुष्यः वस्तुतः लोके आसीत्। इदं न काल्पनिकम्, वस्तुतः एवं भूति। तस्य अग्निमित्रस्य पट्टमहिषी धारिणी, अन्या च वर्तते प्रियमहिषी इरावती इति। एवं सत्योरपि द्वयोः भार्ययोः सः कदाचित् मालविकां पश्यति। तदनन्तरं तयोः प्रेम कथं वृद्धम्। मालविकायाः पाणिग्रहणम् अयं करोति। तत्र पट्टमहिषी धारिणी अपि स्वयमेव अङ्गीकारं ददाति इति कथा अत्र दृश्यते। अस्मिन् नाटके 5 अङ्काः सन्ति। अतीव चातुर्येण नाटकं निबद्धम्। विशेषतः अत्र विदूषकस्य पात्रम् अतीव मुख्यं वर्तते अस्मिन् नाटके। एतत् नाटकं वयं किञ्चित् अवलोकयामः इति मम अभिप्रायः। तत्र नान्दीपद्यम् एकैश्वर्ये स्थितोऽपि प्रणत बहुफले यस्वयं कृत्तिवासः कान्ता सम्मिश्र देहोऽपि अविषय मनसां यत्परस्तात् यतीनां केषुचित् पुस्तकेषु यः पुरस्तात् यतीनाम् इति वर्तते। उभयमपि सम्भवति। अष्टाभिर्यस्य कृत्स्नं जगदपि तनुभिर्बिभ्रतो नाभिमानः सन्मार्गालोकनाय व्यपनयतु सवस्तामसीं वृत्तिमीशः। सः ईशः वः युष्माकं तामसीं वृत्तिम् अपनयतु। किमर्थम्? इदानीं यत्र तमः वर्तते तत्र मार्गालोकनं न शक्यं। मार्गस्य अवलोकनाय तमः दूरी भवेत्, प्रकाशः अपेक्षितः। मार्गशब्देन नृत्यविशेषः कथ्यते। नृत्यविशेषस्य नाम मार्गः इति। अस्मिन् नाटके प्रथमाङ्के एव मार्गाख्यं नृत्यं प्रदर्शयति मालविका। तदपि अत्र सूच्यते। सन्मार्गालोकनाय इति सत्पथदर्शनाय इति एकः अर्थः। किन्तु अस्मिन् नाटके एतादृश मार्गाख्यं नृत्यं प्रदर्शयिष्यते इत्यपि अत्र ज्ञायते। सन्मार्गालोकनाय तमः तामसीं वृत्तिम् ईशः दूरीकरोतु, सन्मार्गालोकनाय व्यपनयतु सवस्तामसीं वृत्तिमीशः। अपि च अत्रत्यः राजा अग्निमित्रः, मित्रवंशोत्पन्नः,
सः कान्ता सम्मिश्रदेहः तस्य इदानीं मालविकया साकं तिस्रः कान्ताः इति भवति। तथापि अत्र एका परिव्राजिका अपि दृश्यते, सन्यासिनी परिव्राजिका अत्र पात्रेषु वर्तते। अतः परस्ताद्यतीनाम् इति परिव्राजिकायाः अपि उन्नतः अयं राजा, अयं धर्मानुसारी इत्यादि अत्र सूच्यते इति प्रतिभा। एवं मंगलपद्यं कृत्वा अत्र सूत्रधारेण अस्मिन् पद्ये उदाहृते मारिषः तत्र आगच्छति। मारिषः नाम पारिपार्श्विकः, परिपार्श्वे भवति इति पारिपार्श्विकः। तत्र सूत्रधारः वदति अभिहितोऽस्मि परिषदा कालिदास ग्रथितवस्तु मालविकाग्निमित्रं नाम नाटकम् अस्मिन् वसन्तोत्सवे प्रयोक्तव्यम् इति परिषदा अभिहितोऽस्मि, तदारभ्यतां सङ्गीतकम् इति सूत्रधारः वदति। किन्तु पारिपार्श्विकः वदति मा तावत् एतत् न युज्यते इति। किमर्थमिति चेत् प्रथितयशसां भाससौविल्लकविपुत्रादीनां प्रबन्धान् अतिक्रम्य वर्तमानकवेः कालिदासस्य क्रियायां गतम्। एवं यदा कालिदासः लिखति तदा अग्निमित्रस्य काले एव अयं बभूव इति ज्ञायते। वर्तमानकवेः कालिदासस्य क्रियायाम् इति कालिदासस्य काले एव एतत् रङ्गे प्रदर्शितम्। बह्व्यः सूचनाः अग्निमित्रस्य परिचयः अस्य आसीत् स्पष्टम् इत्येव सूचयन्ति। अतः तथा वदति। कालिदासस्य क्रियायां कथं बहुमानः इति। क्रिया इति शब्दः कृतिः इत्यर्थे उपयुज्यते। कालिदासस्य क्रिया इति कालिदासेन रचितः ग्रन्थः इति अत्र ज्ञायते। तदा सूत्रधारः वदति विवेकविश्रान्तम् अभिहितम् इति। त्वया यदुक्तं विवेकविश्रान्तं, विवेकराहित्यात् त्वम् एवं वदसि। वर्तमानः कविः इति एतावन् मात्रेण नाटकं न प्रदर्शनीयम् इति नास्ति। यत् नाटकम् उत्तमं वर्तते तत् प्रदर्शनीयं, तत् पुराणं वा भवतु नवीनं वा भवतु। अतः एव सुप्रसिद्धः अयं श्लोकः, सुप्रसिद्धमिदं पद्यं तत्र वर्तते। पुराणमित्येव न साधु सर्वं न चापि काव्यं नवमित्यवद्यं सन्तः परीक्ष्य अन्यतरद् भजन्ते मूढः परप्रत्यय नेह बुद्धिः। सर्वं प्राचीनम् इत्येतावन् मात्रेण श्रेष्ठमिति नास्ति। यद्यत् प्राचीनं प्राचीनैः यद्यदुक्तं तत्सर्वम् उत्तममेव काव्यम् इति नास्ति। पुराणम् इत्येव सर्वं साधु न भवति। न चापि काव्यं नवमिति अवद्यं भवति। अवद्यं दोषयुक्तं। वक्तुः साम्प्रतिकत्वमेव दोषः इति जनाः चिन्तयन्ति चेत् का गतिः। अयम् अस्माकं काले वर्तते, अनेन किं वा नूतनं कथ्यते इति न चिन्तनीयम्। सर्वेपि आचार्याः, सर्वेपि ऋषयः तस्मिन् काले वर्तमानाः एव। तस्मिन् काले अन्ये किं चिन्तयन्ति स्म, अयं साम्प्रतिकः अस्माकं काले एव वर्तते, अस्माभिरेव दृष्टः सः, तस्य को विशेषः इति। एवं न चिन्तनीयम्।
न चापि काव्यं नवमित्यवत्यं। सन्तः उत्तमाः जनाः इति एकः अर्थः, विद्वांसः इति अन्यः अर्थः। विद्वान् विपश्चित् दोषज्ञः सन् सुधीत् कोविदो बुधः। सन् सन्तौ सन्तः सन् इति शब्दस्य विद्वान् इत्यर्थः। तस्मात् विद्वांसः किं कुर्वन्ति, परीक्ष्य अन्यथा भजन्ते। पुराणं वा भवतु नवीनं वा भवतु, एतत् गुणवत् तद् ग्राह्यम्, यत् सावध्यं दोषसहितं तत् त्याज्यम् इत्येव भावयन्ति। अतः सन्तः परीक्ष्य अन्यतर भजन्ति। मूढाः किं कुर्वन्ति, परप्रत्यय नेय बुद्धिः मूढः। तैः उक्तम् एतैः उक्तं स्वयं परीक्षितुं तस्य शक्तिः नास्ति मूढस्य। अन्यैः कैरपि उक्तमिति कृत्वा तत् गृह्णाति, अथवा अन्यैः तैः उक्तम् इदानीन्तनं न प्रयोजनवत् इति, अतः सः परित्यजति। अन्यबुद्ध्या यः एवं चिन्तयति सः मूढः। अत एव अस्माकं गुरवः कदाचित् यं कमपि तिरस्कर्तुं सः परप्रत्ययने बुद्धिः इति वदन्ति स्म। मूढः इति वक्तुं यदि उच्यते तस्य मनसि लज्जा स्यात् इति कृत्वा परप्रत्ययने बुद्धिः तस्य अर्थः स एव। आर्यमिश्राः प्रमाणम्। मिश्रशब्दः पूज्यवाचकः, वाचस्पति मिश्रः। किमर्थं मिश्रः इति, तस्य मिश्रणं जातम् इति नार्थः। मिश्रशब्दः पूज्यवाचकः, पूज्यः वाचस्पतिः इत्यर्थः। मिश्रशब्दस्य तादृशः अर्थः वर्तते। अत एव आर्यमिश्राः पूज्याः आर्याः। तत्र प्रेक्षकेषु ये पूज्याः आर्याः सन्ति ते प्रमाणम् आर्यमिश्राः प्रमाणम्। तेन हि त्वरतां भवान् शिरसा प्रथमगृहीताम् आज्ञामिच्छामि परिषदः कर्तुम् देव्या इव धारिण्याः सेवादक्षः परिजनोऽयम् इति सूत्रधारः वदति। परिषदः आज्ञाम् अहं कर्तुम् इच्छामि। यथा देव्याः पट्टमहिष्याः धारिण्याः वचनं गृहीत्वा इयं परिचारिका सेवासक्ता भवति, तथैव अहमपि आज्ञां वहामि। तत्र उत्तरत्र देव्याः धारिण्याः काचन परिचारिका रंगे प्रविशति इति सूचनां दत्वा सः निर्गच्छति। सर्वदापि किं भवति इति पूर्वं सूचना देया। अतः देव्या इव धारिण्याः सेवादक्षः परिजनोऽयम्। तदा तत्र वकुलावलिका नाम काचन चेटी प्रविशति, अन्या चेटी च तत्र भवति। तदनन्तरं तत्र गणदासः इति सः प्रविशति। अतः मिश्रविष्कम्भकः इति अस्य नाम। यदि केवलं प्राकृते एव सर्वं वर्तते तदानीं मिश्रविष्कम्भकः न भवति। किन्तु संस्कृतभाषायां भाषमाणः एकः वर्तते चेत् तदा नीचपात्रम् अपि वर्तते, उच्चपात्रमपि वर्तते इति कृत्वा मिश्रविष्कम्भकः इति द्वयोः संस्कृतप्राकृतयोः मिश्रणं तत्र दृश्यते। तस्मिन् विष्कम्भके यः वाग्व्यापारः प्रवर्तते तेन कथा क्व वर्तते इति अस्माभिः ज्ञायते, किं प्रस्तूयते इति तत्र ज्ञायते। अतः मिश्रविष्कम्भकः
तत्र प्रयुज्यते। तत्र चेति प्रविश्य प्राकृतभाषायां वदति तस्य संस्कृतच्छाया इत्थं वर्तते। आज्ञप्तास्मि देव्या धारिण्या अचिरप्रवृत्तोपदेशं चलितं नाम नाट्यम् अन्तरेण कीदृशी मालविकेति नाट्याचार्यम् आर्यगणदासं प्रष्टुं तत् यावत् सङ्गीतशालां गच्छामि। एवञ्च अस्माभिः किं ज्ञायते तत्र मालविका इति काचन युवतिः वर्तते। तस्याः नाट्यगुरुः गणदासः। गणदासः अध्यापयति, मालविका अधीते, नाट्यम् अधीते शिष्या। किं बोध्यते एतत् सर्वं किमर्थं ज्ञातव्यमिति चेत् कालिदासस्य नाट्यशास्त्रे कियत् ज्ञानमासीत् इति एतत्। चलितं नाम नाट्यं, तादृशचलितं नाम नाट्यम् अध्यापयति गणदासः। तस्य ग्रहणे मालविका कीदृशी वर्तते, किं सम्यक् अधीते, सम्यक् जानाति उत न इति जिज्ञासते धारिणी। किमर्थमिति चेत् इयं मालविका धारिण्या गृहीता, धारिण्याः आश्रये वर्तते मालविका। सा मालविका रूपवती, अतीव कुशला। इयं नाट्ये परिणतिं प्राप्नोतु इति दृष्ट्या गणदासस्य शिष्यां कृतवती धारिणी। शिष्या अस्याः नूतनगृहीतायाः मालविकायाः नाट्यविद्यायां प्रगतिः कियती जाता इति ज्ञातुमिच्छति। अतः गोकुलावलिकां प्रेषितवती। अतः इयं गोकुलावलिका वदति अहं सङ्गीतशालां गच्छामि, तत्र गणदासं दृष्ट्वा शिष्यायाः विद्याप्रगतिः कियती इति ज्ञास्यामि इति। एवं तस्याम् आगतायां तत्र अन्या चेटी तत्र आगच्छति, कौमुदिका नाम चेटी तत्र आगच्छति। तां पृच्छति, तस्याः कौमुदिकायाः हस्ते आभरणं वर्तते, आभरणं हस्ते। कियत् आभरणदर्शने सा आसक्ता इति चेत् पुरस्तात् विद्यमानां गोकुलावलिकां नैव अवलोकयति। अतः पृच्छति, अला कौमुदिके कुतस्ते इयं धीरता यत् समीपेनापि अतिक्रामन्ति इतो दृष्टिं न ददासि, समीपे एव गच्छसि, मां न पश्यसि, मयि दृष्टिं न क्षिपसि, किमर्थमेवं? गोकुलावलिका, सखी इदं देव्याः शिल्पिसकाशात् इदान् आनीतं नागमुद्रासनाथम् अंगुलीयकं स्निग्धं निध्यायन्ति तव उपालम्बे प्रतिपतितास्मि। राज्ञी प्रेषितवती, तत्र यः स्वर्णकारः अंगुलीयकं करोति तस्मात् अंगुलीयकम् आनय इति। तस्मिन् अंगुलीयके नागमुद्रा वर्तते। कालिदासस्य अंगुलीयकेषु अतीव प्रीतिः इति प्रतिभाति। तत्रापि अभिज्ञानशाकुन्तले अंगुलीयकस्य कथा दृश्यते खलु। अत्र केवलम् इदम् अंगुलीयकमिति एकदा प्रस्तावः न, अपि तु उत्तरत्र कथायाम् एतदपेक्ष्यते। तत्र पुनः नागमुद्रा सनातम् अंगुलीयकम् इति कथायां भविष्यति। अतः अत्रैव सूक्ष्मतया तद्विषये वदति। नागमुद्रा सनातम् अंगुलीयकं निध्यायन्ति
पश्यन्ति इत्यर्थः। निध्यायति इत्यस्य पश्यति इति। निध्यायन्ति तव उपालम्बे पतितास्मि, तव निन्दायाम् इदानीं पात्रीभूतास्मि। अहं तु आभरणदर्शने आसक्ता, अतः त्वं माम् उपालभसे, मां निन्दसि, मां पश्यन्ति अपि अपश्यन्ति इव गच्छसि, किमर्थमिति। तथा मुकुलावलिकापि पश्यति, अतीव सुन्दरम् अङ्गुलीयकम्, स्थाने सज्जति दृष्टिः। स्थाने इत्यस्य युक्तम् इत्यर्थः। युक्ते द्वे साम्प्रतं स्थाने इति, साम्प्रतम् इति स्थाने इति अव्ययम्। स्थान शब्दस्य सप्तमी एकवचनं न, अपि तु स्थाने इति अव्ययम्। दृष्टिः सज्जति इति स्थाने इति युक्तमेव। तादृशं सुन्दरम् अङ्गुलीयकम्, अतः यः कोऽपि पश्यति तस्य दृष्टिः तत्रैव सक्ता भवति। स्थाने खलु सज्जति दृष्टिः। अनेन अङ्गुलीयकेन उद्भिन्न किरणकेसरेण कुसुमितैव ते अग्रहस्तः प्रतिभाति। कीदृशम् अङ्गुलीयकमिति चेत् तत्र उद्भिन्न किरणकेसरं, यथा पुष्पे केसराः भवन्ति तथा अत्र किरणाः एव केसराः। तादृशेन तव हस्तं कुसुमित इव, हस्तः कुसुमित इव प्रतिभाति। हला कुत्र प्रस्थितासि इति सः पृच्छति। देव्या एव वचनेन नाट्याचार्य आर्य गणदासं प्रष्टुम् उपदेशग्रहणे कीदृशी मालविका इति। गणदासेन उपदेशः क्रियते, बहवः शिष्याः भवन्ति, गुरुः उपदिशति, केचित् गृह्णन्ति केचित् न गृह्णन्ति। मालविका कीदृशी वर्तते ग्रहणे इति प्रष्टुं तत्र गच्छामि। सखी ईदृशेन व्यापारेण असन्निहितापि दृष्टा किल सा भर्त्रा, तथा अत्र अंकुररूपेण ददाति। धारिणी राजा कदापि मालविकां न पश्येत् इति इच्छति। मालविका तथा युवती सुंदरी, तां राजा यदि पश्यति तस्य प्रीतिः तत्र गच्छति इति कृत्वा कापि भार्या नेच्छति। अतः मालविकायाः दर्शनमेव राज्ञः यथा न स्यात् तथा निगूहयति, आच्छादयति। तथापि राज्ञा मालविका दृष्टा, कथमेतत् संजातम् इति प्रश्नः। राजा कथम् अपश्यत् इमां मालविकाम्। तदा वदति, शृणु चित्रशालां गता देवी प्रत्यग्रवर्णरागां चित्रलेखाम् आचार्यस्य अवलोकयन्ती तिष्ठति। तस्मिन् अन्तरे भर्ता उपस्थितः। तत्र चित्रशाला वर्तते। एकस्मिन् चित्रे धारिण्या साकं मालविकापि स्थिता आसीत्। आचार्यः चित्रं कथं लिखितवान् इति पट्टमहिषी पश्यन्ती वर्तते। तस्मिन् काले अकस्मात् राजा तत्र उपस्थितः। आह्वानरहित एव कथञ्चित् तत्र आगतः। ततस्ततः तथा किमभूत्? उपचारानन्तरम् एकासनोपविष्टेन भद्रा चित्रगतायाः देव्याः परिजनमध्ये गताम् आसन्नदारिकां दृष्ट्वा देवी पृष्टा। चित्रं पश्यति, तत्र कापि नूतना युवती राज्ञा साकं स्थिता दृश्यते। अतः सः पप्रच्छ, राजा पप्रच्छ, किमिति पृष्टवान्।
अपूर्वेयं दारिका तव आसन्न आलिखिता किन्नामधेया इति तस्य कुतूहलम्। अत्र आलिखिता इति पदं सम्यक् द्रष्टव्यम्। आलिखिता इत्यस्य कोऽर्थः? चित्ररूपेण लिखिता इत्यर्थः, न केवलम् अक्षराणां लेखनम्। आलिखति आङ्ग्लभाषा ड्रायिङ्ग्, नाट् रैटिङ्ग्, ड्रायिङ्ग् इत्यर्थे आलिखति इत्यस्य ड्रायिङ्ग् इत्यर्थः। अत एव संस्कृतभाषायाम् आलेख्यम् इति शब्दस्य चित्रम् इत्यर्थः। आलेख्यगता इति चित्रगता इत्यर्थः। तस्मात् आलिखिता किन्नामधेया, अस्याः नाम किम् इति राजा पृच्छति। तदा चेटी वदति, ननु आकृतिविशेषे आदरः पदं करोति। सर्वदापि तथैव लोके आकृतिविशेषः यत्र दृश्यते तत्र जनानां कुतूहलं जायते। भवद्भिः लियोनार्डो डा विन्सी इत्यस्य नाम श्रुतं। सः कथं प्रसिद्धो बभूव? सः वस्तुतः अनाथः, श्रीमतः गृहे जातः। अतीव श्रीमान् कश्चिदासीत्, धनिकः। तस्य गृहे काचन दासी, धनिकात् दास्यां जातः लियोनार्डो डा विन्सी। न ऊढायां विवाह संबंधे न जातः, अतः आङ्ग्लभाषायां बैस्टर्ड इति कथयन्ति। लियोनार्डो डा विन्सी वास् ए बैस्टर्ड। तस्य माता ऊढा नासीत्, विवाहिता नासीत्। अतः मातुरपि पुत्रे अनासक्तिः, पितुस्तु अवज्ञा। अतः सः अनाथः जातः। किन्तु तस्य विशेषशक्तिः आसीत् चित्रणे। अतः एकस्य महागुरोः, तस्मिन् काले यः प्रसिद्धः आसीत् चित्रकारत्वेन, तस्य शिष्यः सञ्जातः। तेन गुरुणा येशुक्रिस्तस्य अद्भुतं चित्रं रचितं। तत्र शिष्यान् अवदत्, क्रिस्तं परितः ये स्थिताः तादृशान् जनान् भवन्तः लिखन्तु इति। अस्य लियोनार्डो इति तस्य नाम, डा विन्सी। विन्सी इति पत्तनस्य नाम, डा विन्सी आफ् विन्सी, लियोनार्डो आफ् विन्सी इत्यर्थः। इटालियन् भाषायां, सः इटली देशे जातः। अतः तेन एकस्याः चित्रं तत्र लिखितं। तदनन्तरं चित्रं प्रदर्शनाय विहितं। जनाः आगच्छन्ति, सर्वेपि मुख्यं चित्रं न पश्यन्ति। एतद् अस्याः चित्रं केन लिखितम् इत्येव पृच्छन्ति। तेन लिखितं यत् चित्रम् अल्पं चित्रं, मुख्यं चित्रं तु तद्वर्तते, किन्तु सर्वेपि तद्दृष्ट्वा आश्चर्यचकिताः, एतत् लिखितं। तदा गुरुः जानाति अस्य प्रतिभा एतादृशी। तदनन्तरं सः लोके प्रसिद्धः भवति। तथा अत्र आचार्येण धारिण्याः अन्यासां च चित्रं रचितं, किन्तु तत्र एका स्थिता, इयं दारिका का इति राजा विशेषतः पृच्छति। ततः अवधीरितवचनो भर्ता शङ्कितो देवीं पुनः पुनः अनुबन्धं प्रवर्तते। दारिणी तस्य राज्ञः प्रश्नस्य उत्तरं ददाति, विषयान्तरं कृत्वा विस्मारयितुम् इच्छति, किन्तु
राजा पुनः पुनः पृच्छति अनुबन्धं करोतु इयं का तस्याः नाम किम् यावत् देवी न कथयति देवी तु न कथयितुं न इच्छति अस्य नामपि अयं जानाति चेत् किं करिष्यति इति तस्याः भीतिः सा न उक्तवती किन्तु राज्ञः पुत्री वसुमती तत्र आसीत् अल्पीयसी पुत्री पिता पृच्छति माता उत्तरं न ददाति इति कृत्वा सा बालिका पितः इयं मालविका इति स्वयम् उक्तवती सा बालिका उक्तवती यावत् देवी न कथयति तावत् कुमार्या वसुलक्ष्म्या आख्यातम् आहुता एषा मालविका इति आङ्ग्लभाषायां यथा फादर् इति न कथयन्ति डैड् इत्यादि डैडी इत्यादि कथयन्ति तथा नाटकेषु पिता बालिकाभिः आहुत्ता इति संबोधनीयः इति नाट्यशास्त्रे कथ्यते तस्मात् आहुत्ता एषा मालविका इति साधते सदृशं खलु बालभावस्य एवं पृच्छति एवं न वदति अहं जानामि किमर्थं न वदामि बालभावे एतत् युक्तमेव ततः परं कथया ततः किं जातं किमन्यत् साम्प्रतं मालविका सविशेषं भर्तृदर्शनात् रक्ष्यते यथा सः सर्वथा तां न पश्येत् तथा रक्ष्यते न कदापि राज्ञा ज्ञातव्यम् इयं मालविका क्व गच्छति क्व वर्तते क्व अधीते इत्यादिकं किमपि यथा न जानीयात् तथा प्रयत्यते अनुतिष्ठ आत्मनो नियोगम् अहमपि एतद् अङ्गुलीयकं देव्यै उपनेष्यामि इति कृत्वा सा गच्छति किन्तु एतावता विष्कम्भकेन अस्माभिः तत्र मालविका चित्रे राज्ञा दृष्टा तस्याः नाम अपि तेन ज्ञातम् इति अयं विषयः अस्माभिः ज्ञायते ततः वकुलावलिका वदति एष नाट्याचार्यः आर्यगणदासः सङ्गीतशालातः निष्क्रामति यावदात्मानं दर्शयामि आर्या वन्दे इति ततः सः वदति भद्रे चिरञ्जीवा इति आर्या देवी पृच्छति अपि उपदेशग्रहणे नातिक्लेशयति वः शिष्या मालविका भवतः क्लेशः न भवति खलु तस्याः बोधने अतिक्लेशं न ददाति खलु तदा अयं गणदासः वदति भद्रे विज्ञाप्यतां देवी परमनिपुणा मेधाविनी चेति न केवलं मम उपदेशं गृह्णाति किन्तु परमनिपुणा मेधाविनी मेधासहिता सा किं बहुना यद्यत् प्रयोगविषये भाविकमुपदिश्यते मया तस्यै तत्तद्विशेषकरणात् प्रत्युपदिशतीव मे बाल गुरोः सकाशात् शिष्यायाः इतः अधिकं किम् अपेक्षितं यद्यत् मया उपदिश्यते प्रयोगविषये नाट्यस्य प्रदर्शनं प्रयोगः इति कथ्यते तद्विषये यद्यत् उपदिश्यते तत्तत् इदानीं त्वम् अभिनय दर्शय इति चेत् विशेषकरणात् मया यावद् उपदिष्टं ततः अपि विशेषं सा दर्शयेत् तत्तद् विशेषकरणात् कथं प्रतिभाति इति चेत् मां सा प्रत्युपदिशते भवतः उपदिष्टं न सम्यक् न अलम् इतः अधिकं कर्तुं शक्यते इति सा मां प्रति उपदिशति वर्तते गत्वा देवीं धारिणीं निवेदय एतादृशी मम शिष्या इति आर्या देवी पृच्छति अतिक्रामन्तीमिव इरावतीं पश्य तत्र वकुलावलिका
इरावत्या न अनुरागवती। इरावती इति अग्निमित्रस्य द्वितीया पत्नी। प्रथमा पत्नी धारिणी, द्वितीया पत्नी इरावती। इरावत्याः महान् गर्वः आसीत्, अहं रूपवती सुन्दरी, ममैव वचनं राजा सर्वदा शृणोति इति। इयं नूतनतया आगता मालविका इयम् इरावतीमपि अतिक्रामति, तथा पश्यामि। कृतार्थः इदानीं शिष्य यस्यां गुरुजनः एवं तुष्यति। तदा गणदासः वदति, भद्रे गणदासस्यापि कुतूहलं, तद्विधानाम् असुलभत्वात् पृच्छामि, कुतो देव्याः तत्पात्रमानीतम्? तादृशाः गृहे गृहे न भवन्ति। मालविका सदृश्याः कन्यकाः गृहे गृहे न भवन्ति। अतीव विशिष्टा सा। तादृशः असुलभाः सुलभतया न लभ्यन्ते। सा देव्या कथं लब्धा, कुतः आनीतमिदं पात्रं, विद्यापात्रं कुतः आनीतम्? तदा गोकुलावलिका वदति, अस्ति देव्याः वर्णावरो भ्राता वीरसेनो नाम। देव्याः भ्राता वर्तते, वर्णे सः किञ्चित् न्यूनः, वर्णावरः इति। इयं तु श्रेष्ठे क्षत्रियकुले सञ्जाता, तस्याः भ्राता एव, किन्तु तादृश उत्तम वंशे न उत्पन्नः। वर्णावरः भ्राता वीरसेनो नाम वर्तते। सः भर्त्रा नर्मदातीरे अन्तपालदुर्गे स्थापितः। एतत् सर्वमपि कालिदासस्य अर्थशास्त्रज्ञानं विवृणोति। राजानः किं कुर्वन्ति इति चेत् स्वदेशस्य सीमायाम् अन्तपालान् नियोजयन्ति। अन्तपालः इति अधिकारी, डेसिग्नेशन् अन्तपालः इति। सीमायां यः रक्षां करोति तादृशः अन्तपालः इति कथ्यते। अयं वीरसेनः अग्निमित्रेण अन्तपालत्वेन एकत्र स्थापितः। नर्मदातीरे अन्तपालदुर्गे स्थापितः। तथा च अग्निमित्रस्य राज्यं, तस्य राजधानी विदिशा, नर्मदापर्यन्तं राज्यम् आसीत् इति ज्ञायते। नर्मदातीरे अन्तपालदुर्गे स्थापितः। तेन शिल्पाधिकारे योग्या इयं दारिका इति भगिन्यै उपायनं प्रेषिता। सा कथं लब्धा तेन वीरसेनेन इति उत्तरतरनाटके स्पष्टी भविष्यति। इदानीं तु कुतूहलं तथैव वर्ततां प्रेक्षकाणाम् इति कृत्वा सा उपायनरूपेण, उपहाररूपेण प्रेषिता। शिल्पाधिकारे योग्यं दारिकेति भगिन्यै उपायनं प्रेषिता। अतः गणदासः चिन्तयति, आकृति विनय प्रत्ययात् येनाम् अनूनवस्तुकां संभावयामि। केचन जनाः भवन्ति, तेषाम् आकृतिं दृष्ट्वैव महानुभावाः इति वयं चिन्तयामः। यत्र आकृतिस्तत्र गुणा भवन्ति। अतः अस्याः आकृतिः, मालविकायाः आकृतिः, आकृति विनय प्रत्ययात्, आकृतिरपि वर्तते, विनयः अपि वर्तते, तत्र प्रत्ययः विश्वासः। तादृश विश्वासात् इमाम् अनूनवस्तुकां संभावयामि। इयं मालविका न साधारणवंशजाता, कस्मिन्नपि राजवंशे जाता स्यात् इति संभावयामि, इति ऊहे। भद्रे मयापि यशस्विना भवितव्यम्। तत्र गुरोः यशः, कीर्तिः कदा प्रसरिष्यति इति चेत् श्रेष्ठाः
शिष्याः यदा भवन्ति शिष्यद्वारा गुरोः कीर्तिः प्रसरति। मयापि यशस्विना भवितव्यम्, अहं यशस्वी भवेयम् इति आशा ममापि वर्तते। यतः पात्रविशेषेऽन्यस्तं गुणान्तरं व्रजति शिल्पमाधातुः जलमिव समुद्रशुक्तौ मुक्तः फलतां पयोदस्या। विद्या पात्र विशेषे निहिता उज्ज्वली भविष्यति, विकसिष्यति। अपात्रे निहिता व्यर्था भविष्यति। पात्र विशेषे न्यस्तं गुणान्तरं व्रजति शिल्पम् आधातु। शिल्पं नाम विद्या। केवलं शिलायां चित्रकरणं न शिल्पम्, अपि तु आर्ट्, कला इत्यर्थे शिल्पम् इति वर्तते। नाट्यशिल्पं, चित्रशिल्पं, गानशिल्पम् इति सर्वमपि शिल्पमिति कथ्यते, आर्ट् इन् जनरल्। शिल्पम् आधातुः गुरोः विशेषं व्रजति। पात्रविशेषे यदा न्यस्तं तदा तस्य दृष्टान्तं ददाति। पयोदस्य मेघस्य जलं समुद्रशुक्तौ पतितं मुक्ताफलं भवति। स्वात्यां सागरशुक्ति मध्ये पतितं सन्मौक्तिकं जायते। स्वाति वर्षम् इति स्वाति नक्षत्रे यदा तत् पतति तदा तत् मुक्ताफलं भवति इति प्रसिद्धिः। अतः वदति जलमिव समुद्रशुक्तौ मुक्ताफलतां पयोदस्य यथा गुणान्तरं व्रजते तथा पात्रविशेषे न्यस्तम् आधातुः शिल्पं गुणान्तरं व्रजति। अथ कुत्र वः शिष्या इति इदानीं मालविका को वर्तते इति गणदासः वदति इदानीमेव पञ्चाङ्गाभिनयम् उपदिश्य मया विश्रम्यताम् इत्यभिहिता दीर्घिकावलोकन गवाक्षगता प्रवातम् आसेवमाना तिष्ठति। मया उपदेशः कृतः, अभिनयस्य उपदेशः कृतः। ततः इदानीं विश्रम्यताम् इति मया उक्ता। सा तत्र प्रवातम् आसेवमाना गवाक्षे इति तिष्ठति। गवाक्षं विण्डो इति इदानीं वातायनं, वातायनं गवाक्ष स्यात् इत्यवरः। सा वातायनस्य समीपे दृष्ट्वा तत्र प्रवातम् आसेवमाना तिष्ठति। तेन हि अनुजानातु मम भार्यः यावदस्याः आर्यस्य परितोषनिवेदनेन उत्साहं वर्धयामि। देव्यै धारिण्यै तस्याः विद्याग्रहणकौशलं निवेदयिष्यामि। मालविकामपि तव गुरुः त्वद्विषये अतीव अभिमानशाली इति अहं वदामि चेत् तस्याः विद्याग्रहणे उत्साहः वर्धते, उत्साहं वर्धयिष्यामि। एवम् आदौ विष्कम्भकेन कथायाः स्थितिः सम्यक् अस्माभिः ज्ञायते। अत्र विरम्य पुनः आगामिनि शनिवासरे प्रथमाङ्कं वयं द्रक्ष्यामः। नमः सर्वेभ्यः।